नवग्रहस्तोत्रम् ॐ जवाकुसुमशङ्काशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दिव्यशङ्खतुशलाभं शिरोदार्णवसंभवं नमामि शशिनं भक्त्या शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्पुञ्जत्समप्रभं कुमारं शक्तिहस्तं च लोहिताङ्गं नमाम्यहं प्रियङ्गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सर्वगुणोपेतं नमामि शशिनः सुतं देवतानां ऋषीणाञ्च गुरुं कनकसन्निभं वन्यभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणलाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनचयव्रख्यं रविसूतं महाग्रहं छायाया गर्भसम्भूतं वन्दे भक्त्या शनैश्चरम् अर्धकायं महाघोरं चन्द्रादित्यविमर्दकं सिंहिकाया सुतं रौद्रं तं राहुं प्रणमाम्यहं पलालधूमशङ्काशं ताराग्रहविमर्दकं रौद्रं रुद्रात्मकं क्रूरं तं केतुं प्रणमाम्यहं व्यसनोक्तं इदं स्तोत्रं यः पठेत् प्रयतः शुचिः दिवा वा यदि वा रात्रौ शान्तिस्तस्य न संशयः वैसर्जम् अतुलं चापि आरोग्यं पुष्टिवर्धनं नरनारीप्यत्यञ्च नित्यं तस्योपजायते तक्षकोऽग्निर्यमो वायुर्ये चान्यग्रहपीडका ते सर्वे प्रशमं यान्ति व्यासो ब्रूयान्न संशयः इति श्रीव्यासविरचितं नवग्रहस्तोत्रं समाप्तम्।